हरे शुद्ध सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्बोधमे सदा गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैतं सर्वं ददाम्यहं संस्कृतस्य तदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य गितेजीवन् आत्मानमाहुलं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। अस्मिन् वर्गे सर्वेषां स्वागतम्। अद्य नूतनविषयः आरम्भं कुर्मः। सन्ध्याः यदि नीरसविषयः अस्ति, इदानीं रसमयविषयः नास्ति, भ्रमः जायते। स्क्रीन् शेर् करोमि। Shutra Sandhi. इंटरनेट कनेक्शन अनस्टेबल यदि सन्देशः आगच्छति पश्यामः। अद्य अहं विषयम् आरम्भं कुर्मः। सुस्थसन्धिः। चकारः चकारः सुस्थसन्धिः। सुस्थसन्धिः इति व्यञ्जनसन्धिः अस्ति। किमपि डिस्टर्बेन्स् अस्ति वा? किंचित ब्रेकअप भवति, परन्तु अहं I am able to understand. Bhagini, I will mute you, Bhagini, Jayanti Bhagini. I will see if Justice voice is helping. Okay. Okay. So, ये दृश्यते वा स्क्रीन्? आम् महोदय। सुत्रसन्धि इत्युक्ते सकारस्य शकारवर्गाभ्यां यदा योगः भवति तदा सकारस्य स्थाने शकारः, तदेव तवर्गस्य यदा शकार चवर्गाभ्यां योगः भवति तदा तस्य वर्गस्य स्थाने चवर्गः क्रमेण आदेशः भवति। इत्युक्ते पूर्ववर्णं या परवर्णं द्वयमपि साधु। सकारः पूर्णवर्णः अस्ति, अतः शकारः परवर्णः अस्ति चेत् तयोः मेलनेन सकारस्य स्थाने शकारः आगच्छति। द्वयोः मिलित्वा शकारः द्वयं संयुक्ताक्षरं भविष्यति। तदा यदा तवर्गस्य तवर्गस्य वर्णः पूर्वं भवति, अनन्तरं चवर्गस्य वर्णः परः भवति। तथा तयोः मेलनेन तवर्गस्य स्थाने क्रमेण चवर्गस्य स्वरस्य परिवर्तनं वर्गस्य परिवर्तनं भवति। इत्युक्ते प्रथमवर्गस्य स्थाने क्रमेण द्वितीयवर्गस्य परिवर्तनं भवति। फर्स्ट वर्ग changes into equivalent in the second varga, that is tavarga which changes to chavarga respective number. Suppose it is tagaraha is the first letter, chakaraha is the excellent letter, the tagara turns into chakaraha. Suppose tavarga is there, then it is jagaraha, then the tagaraha turns to jagaraha. Note that tavarga only first only will become chakara only, depends on which varga is the tavarga is there. Suppose jagaraha is dagaraha asti chet तृतीयः तकारः तृतीयः वर्णः दकारः अस्ति चेत् अनन्तरं चकारः अस्ति चेत् तत्र जकारः अस्ति चेत्
तस्य जगारस्य तगारस्य स्थाने जगारः आगच्छति। तकारः प्लस चवर्गः चकारः और चकारः चकारः प्लस तगवर्गः बिकम चवर्गः। सकारः चकारः सकारः चवर्गः चकारः और चवर्गः चकारः योग सकारः शकारः भविष्यति। अत्र उदाहरणेन अहं वदामि। एक चषकद्वयं स्वीकरोतु। एकचषके शुद्धजलम्, एकचषके समुद्रजलं। यदि अहं समुद्रजलं शुद्धजले स्थापयति चेत् कस्य हानि भवति? शुद्धजलस्य हानि भवति। यदि वयं शुद्धजलं समुद्रजले स्थापयति चेदपि हानि कस्य भवति? शुद्धजलस्य एव हानि भवति। तादृशमेव तवर्गः सकारः तादृशमेव तयोः शुद्धजलमस्ति, परन्तु तेषां मेलनेन चवर्गस्य मेलनेन चवर्गस्य रूपेण परिवर्तनं भवति। अवगतं वा? उदाहरणं सम्यक् वा? कीदृश उदाहरणं? तवर्गः दुर्बलः अस्ति, चवर्गः बलवत् अस्ति। बलवत् अस्ति, तो तस्य मेलनेन दुर्बलः तवर्गः बलवत् चवर्गरूपेण परिवर्तनं भविष्यति। तत्र उदाहरणं पश्यतु। सत् चित्। तकारः कथमः वर्गः तवर्गस्य? प्रथमवर्गः। चकारस्य प्रथमवर्गः कः? चकारः। तो तकारस्य परिवर्तनं चकाररूपेण भविष्यति। अतः सत् बिकम सच्, सच् चित् द्वयोः मेलनेन सच्चित् इति डबल च दट इज चकारद्वयं चवर्णद्वयम् अस्ति, तो सच्चित् इति परिवर्तनं भवति। अपगतं वा? तकारः प्रथमवर्णः अस्ति तकारतवर्गे, तस्य चवर्गस्य क्रमेण परिवर्तनं भवति। तवर्गस्य स्थाने चवर्गस्य प्रथमः वर्णः भविष्यति। अतः सत् बिकम सच्, सच्चित्। महोदय, एक प्रश्नः अस्ति। इस् देयर अ वर्ड सञ्चित्? अग्रे पश्यामः। इदानीं सरलरूपेण वयं पठामः। अनन्तरम् अन्यः जस्वसन्धि इति सन्धिः अस्ति, तत्समये किञ्चित् परिवर्तनं भविष्यति। अतः इदानीं एतदेव स्वीकरोतु। तकारस्य स्थाने चकारः अस्ति, सच्चित् इति रूपं भविष्यति। वास्तवतया तत्र जस्वसन्धि आगच्छति, परन्तु अग्रे पठामः। इदानीं मास्तु, इदानीं एतदेव साधु। सत् तकारस्य प्रथमवर्णः अस्ति, क्रमेण चवर्गस्य चकारः अस्ति, तो तच्चित् इति रूपं भविष्यति। अन्यत् च अत्र अपि तकारः प्रथमवर्णः अस्ति, तत्र तस्य परिवर्तनं चकारस्य प्रथमवर्गे एव भविष्यति। अतः अन्यच्च चकारद्वयं भविष्यति। तकारस्य स्थाने चकारः आगच्छति। अत्र यच् न, अत्र नकारः इस् तवर्गः। तवर्गस्य पञ्चमः वर्णः अस्ति नकारः। चकारस्य पञ्चमः वर्णः कः? तस्य नकारस्य स्थाने ञकारः आगच्छति। यच् ज्ञ इति परिवर्तनं भविष्यति। अवगतं वा? अत्र तकारः अस्ति, तकवर्गस्य वर्णः अस्ति नकारः। अत्र चकारस्य जकारः अस्ति,
परन्तु जकारः तृतीयवर्णः अस्माकं आवश्यकता नास्ति तत्र अस्माकं ध्यानं तत्र एव गन्तव्यं नकारः पञ्चमवर्णः तो नकारस्य स्थाने चवर्गस्य पञ्चमवर्गः ञकारः यज्ञः इति भवति यज्ञः अत्र विसर्गः अस्ति टङ्कणदोषः अस्ति सूत्र अस्ति सूत्रस्य आवश्यकता नास्ति सूत्र पौरुषम् इस् तो चुनास्युः तोः रभस्तु सा and tavarga su रभस्तु सा and savarga चुना third विभक्ति विद्या विभक्ति अत्र शिशुच्छेदे अत्र देखो सकारस्य सकारस्य स्थाने सकारः आगदेशः भवति अतः शिशुच्छेदे सकारस्य स्थाने सकारः आगच्छति शिशुच्छेदे सकारस्य स्थाने सकारः आगच्छति शिशु छेदे इति संयुक्तरूपेण शिशुच्छेदे इति सन्धिकार्यं भविष्यति मनश्चञ्चलम् अत्र मनस्सकारमस्ति अनन्तरं चकारमस्ति सकारस्य स्थाने सकारः आगच्छति अतः मनश्चञ्चलम् इति रूपं भविष्यति सकारः चकारः मनश्चञ्चलम् सुहृत् जगाम अत्र दगारः तृतीयवर्णः अस्ति चकारस्य चवर्गस्य तृतीयवर्णः कः जकारः जकारः तत्र सुहृत् जगाम Namaste ji, Madhumati here. Can I ask a doubt? Yeah. See, there was one conjugation where you were talking about nakara being the fifth. So can I see that again? Yeah. So in that you have edge plus nakara, but ja is there in the Purva Pada, right? So that is what I told you. Don't see the first Purva Pada. Purva Pada, we have now nothing to do with the Purva Pada. We have to only consider about the Parapada. See, we have to worry about Tavargaha Sakaraha. तस्य एव चिन्तनं भविष्यति तेषाम् एव चिन्तनं भविष्यति नकारः कस्मिन् वर्गे अस्ति तवर्गे अस्ति पञ्चमवर्गः वर्णः अस्ति पञ्चमवर्णस्य समानवर्णः चकारे चवर्गस्य कः अस्ति ञकारः अस्ति तो नकारस्य परिवर्तनं ञकाररूपेण परिवर्तनं भवति यच् यज् ज्ञ यज्ञ इति अन्तिमरूपम् you know, above that you have said takaraha plus maybe I missed that section, takaraha plus chavargaha or sakaraha plus chavargaha. So my question was this Purvapadam does not fall under takaraha or the reverse sakara. order also true. See here the order can be reversed. Kramaha vivrita viruddhaha rupena abhi bhavati. Order can be reversed also. First we can become chavarga, then tavarga comes, or first tavarga comes, then chavarga comes, then also the parinamaha ekaha eva bhavati. That I forgot to tell you. So the pradama vargaha tavargaha ya sakaraha bhavatu harasi, dutiya vargaha savargaha tvakara vargaha vyahagati. अनन्तरं तस्य विविधरूपेण अपि क्रमः विपरीतः भवति चेदपि सन्धिकार्यं भविष्यति अत्र दुर्बल दुष्बलवर्णः अस्ति तवर्गः इति चिन्तनीयं तो दुर्बलस्य बलवत् रूपेण परिवर्तनं भवति बलवन्तः वर्णः अस्ति चवर्गः अशवर्गः अत्र शन शंभु अत्र का भविष्यति लावण्य भगिनी भवती वदति वा कोऽपि
Nakarah mute will Nakar- be नकारस्य स्थाने ञकारः भवति वा? Nyakarah, yeah. आम् आम् अत्र नकारः is शम्भुः Nakaraha is in the Tavarga. The corresponding Tavargaha, Panjama Vargaha in Chakaraha is Nyakaraha. So, I don't know whether it is typing properly or. I think the second one. second one. सेकेण्ड् वन् बट् अत्रापि जकारः अपि अस्ति Jakara abhi agachati. Oh. इदानीं सम्यक् भवति संज्ञं शम्भु अपगतं वा आम् महोदय बृहत् छत्रं इत गच्छ च आगच्छति प्रथम च प्रथमं शकारः आगच्छति सः बृहत् चकार चकार महोदय एक प्रश्नम् अस्ति sometimes बृहत् sometimes बृहद् what's correct that is what I am telling you there is a sandhi jaswa sandhi tatra यदा वयं जस्व सन्धि पठामः तत्समये स्पष्टं भविष्यति इदानीं तत्र एव ध्यानं ददातु अस्तु जस्व सन्धि इति सन्धि अस्ति तत्समये वयं पठामः किमर्थं कुत्र भविष्यति इति बृहुच् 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 छत्रम् आम् बृहुच् but why is it there takara न यादति sorry in Tamil there is a saying I don't know if everybody knows Tamil but enga theritalam penga theriyunga so तत्र बृहत् इति तकारः अस्ति तकारस्य स्थाने शकारः अस्ति प्रथमवर्णः परवर्णः द्वितीयवर्ग चकारः अस्ति चेदपि तकारस्य एव प्रबलवर्णेन एव परिवर्तनं भवति तथा बृहत् छत्रम् इति एव भविष्यति आम् अवगतं वा आम् महोदय इदानीम् एतत् ज्ञात्वा तत्र किं भविष्यति एतद् Takarastane Jakara. दकारः इस् तृतीयवर्णः corresponding क्रमेण वर्गः अस्ति जकारः सो एतत् ज्ञात्वा और एतत् ज्ञात्वा अवगतं वा स्पष्टं वा आम् महोदय स्पष्टं तपश्चर्या कथं भविष्यति Sakarastane Shakara. सकारस्य स्थाने शकारः आगच्छति तत्र
तपश्चर्या स्पष्टं वा? आम् इदानीं गुणिञ्जयः एक प्रश्नं महोदय द फर्स्ट तपश्चर्या can I read cha up and cha down or no? which is coming first? शकारः अस्ति वा चकारः? Sakarah. Shakarah. Shakarah is in the top and chakara is down. Astu. Okay. धन्यवादः. That automatically comes. It is not I am doing it. It comes automatically. When I put both first Shakaraha then Chakaraha, क्रमेण आगच्छति तपश्चर्या. गुणिञ्जयः तत्र का भविष्यति? अन्य कपि सपना भविष्यति वा? सपना महोदय. स्वप्ना महोदय. My internet is unstable. I'll try if you can hear me. Gunin as Nyava Guninjaya. ञकारः आगच्छति गुणिञ्जयः. गुणिञ्जयः जय सर्गः अस्ति चेत् जयः गुणिञ्जयः गुणिञ्जयः. So you have to only see the first तवर्गस्य कः वर्णः तस्मिन्नेव परिवर्तनं करणीयं. तत् अनन्तरं योजयित्वा गुणिताक्षरेण रूपेण करणीयं. सो यत्र यत्र गुणिनाक्षरः भविष्यति तत्र एव सन्धिकार्यं भविष्यति इति अहं जानीमः. सत् चिद्रूपम्. तत्रापि किं भविष्यति? अखिल महोदय. अखिल महोदय म्यूट् मध्ये अस्ति वा? एकनिमिषं. तकारस्य प्रथमपदस्य तकारस्य स्थाने चकारः भविष्यति. सच्चित् रूपम्. डबल चकारद्वयं सच्चित् रूपम्. तो सरलं वा? इति सरलमेव. इदानीं संशयः अस्ति वा? परिवर्तनं प्रथम तकारवर्गस्य या सकारवर्णस्य एव परिवर्तनं करणीयम्. अग्रे गच्छामः. अग्रे मृत्युशकटिका. अत्र का भविष्यति? मृत्युशकटिका. अहं वदिष्यामि वा महोदय? पूर्वपदस्य अन्तिमवर्णः तकारः अस्ति. तु वर्गात् प्रथमवर्णः. परपदस्य आदौ शकारः अस्ति. अतः तकारस्य स्थाने च वर्गस्य प्रथमवर्णः आगच्छति. इत्युक्ते तकारस्य स्थाने च आगच्छति, चकारः आगच्छति. अतः मृच् शकटिका.
सम्यक् वा? मृत्शकटिका आं महोदय। उज्जीवनं का वदति? अत्र अद्य अटेण्डेन्स् का 8 अस्ति 8 स्वप्ना भगिनी स्वीकरोति वा? ओके। उज्जीवनं दकार स्थाने जकार आगच्छति। उज्जीवनम् उज्जीवनं। समं जीवनम्। अग्रिमे मधुमती महोदय भवती करोति वा? So Bayakrit Jashaha Takarastani Chakaraha चकारस्थाने Bayakrit Jashaha Bayakrit Jashaha. What does that mean? Jashaha. Jashaha is one kind of a bird or something. I thought it was a rabbit, not sure though. rabbit इत्युक्ते शशः. Shashaha is it? Okay. Jashaha इत्युक्ते अहमपि स्मृतवान् Flag or something? Do you? I don't know. Jashaha. किमस्ति बायकृत् जशः इत्युक्ते दृष्ट्वा वदामि अहं दृष्टवान् कथमपि लिखितवान् इदानीम् अहं न स्मरामि कः अस्ति पश्यामः अनन्तरं पश्यामः परिकल्पना स्पष्टमस्ति कान्सेप्ट् इस् क्लियर् दट् इस् फस्ट् थिङ्ग् अनन्तरं वाक्यार्थः किं भवति इति झषः इत्युक्ते फिश् महोदय। फिश् बायकृत् जशः the fish is also बायकृत् अस्ति धन्यवादः Even the zodiac sign Pisces is also called झषः। बायकृत् जशः बायकृत् जशः तेजश्चयः पल्लवी भगिनी भवती एव करोतु। आम् आम् सकारस्य शकारः भवति तेजश्चयः। तेजश्चयः स्वप्ना भगिनी भवती करोति वा? आम् तकारस्य स्थाने चकार उच्चारणम्। चारणम् अवगतं वा? सम्यक् अवगतं वा? भवत्यः सर्वे गृहकार्यं कर्तुं शक्नुवन्ति इति अहं चिन्तयामि। चुष्टसन्धिः अग्रे गच्छामः। महोदय बैच 1 गृहकार्यं वयमपि कर्तुं शक्यते। समानमेव सर्वे समानमेव। अस्तु इदानीं भवत्यः सर्वे अवगतवन्तः खलु कथं करणीयम् इति। अत्र एकः एक्सेप्शन् अपि अस्ति खलु महोदय। शकारस्य अनन्तरं
तवर्गः आगच्छति चेत् तत्र सन्धिः न भवति खलु। अग्रे अग्रे पश्यामः। इदानीं सरलरूपेण पठतु, अनन्तरम् एकमेकं कृत्वा अपवादः अपि भविष्यति, कथं भविष्यति, कुत्र भविष्यति इति अग्रे पश्यामः। इदानीं सरलरूपेण शुष्वसन्धिः अवगच्छन्तु, अनन्तरम् अग्रे पश्यामः अपवादः किं किम् अस्ति इति। अतः अपवादः इति प्रश्नः इति अस्ति। प्रश्नः तत्र प्रश्नः एव भविष्यति, ञकारस्य तत्र परिवर्तनं न भवति, तत्र अपवादः अस्ति। प्रश्नः इत्युक्ते सकारस्य अनन्तरं नकारः, नकारस्य किमपि परिवर्तनं न भवति, तथा प्रश्नः एव तिष्ठति। परन्तु प्रश्नः इति किमपि वाक्यम् अस्ति वा इति अहं न जानामि, परन्तु अत्र उदाहरणानि दत्तमस्ति। उदाहरणं दत्तमस्ति, प्रश्नः सकारस्य नकारस्य परिवर्तनं न भवति, ञकारस्य आदेशः न भवति तत्र। तत्र विश् योगनः विष्णः इति एव, तत्रापि सकारस्य अनन्तरं सकारस्य नैव। परन्तु एतावता विरलाः एव सन्ति, अतः तत्र आवश्यकं नास्ति इति चिन्तयामि। ज्ञानार्थम् अहं पश्यामि। विश् इति अस्ति चेत् विश्योगनः तत्र सन्धिनियमम् अनुसृत्य किं भविष्यति, विश् प्रयोगज्ञा इति भविष्यति खलु। नकारस्थाने ञकारः आगच्छति, तत्तु अत्र न आगच्छति, विष्णु एव तिष्ठति। अपवादः। Is this also Shtutva Sandhi or is this no Sandhi form, Prakriti Bhava eva? तत्र चुत्वं न भवति इति उक्तवन्तः। अनन्तरं किमपि प्रक्रिया अस्ति इति अहं दृष्ट्वा वदामि। विष्णः तत्र नकारस्य ञकारः तत् चुस्वसन्धिः न भविष्यति। किमर्थं न भविष्यति इति व्याकरणनियमः अस्ति, तदग्रे पश्यामः। अनन्तरं प्रश्नः अपि तादृशमेव। नकारस्य परिवर्तनं न भवति, शुत्सन्धिरूपेण न भविष्यति, अपवादः। अग्रे गच्छामः। ष्टुष्टसन्धिः समानमेव। चवर्गस्य स्थाने टवर्गः आगच्छति, सकारस्य स्थाने शकारः आगच्छति, समानमेव। परिवर्तनमेव तवर्गस्य सवर्णस्य एव भविष्यति, तवर्गस्य सवर्णस्य एव भवति, क्रमेण भविष्यति। सकारः तवर्गः, शकारः टवर्गः, शकारः प्लस् टवर्गः, ता प्लस् टवर्गः शवर्गः, ता टवर्गः प्लस् शकारः योग तवर्गः टवर्गः, सकारः योग टवर्गः शवर्गः और टवर्गः सकारः योग सहारः शकारः एव। विपरीतरूपेण अपि समान एव। अत्र तवर्गस्य स्थाने क्रमेण तवर्गस्य अक्षराणां परिवर्तनं भवति, सकारस्य स्थाने शकारस्य परिवर्तनं भवति।
चुष्टुसन्धेः उदाहरणानि न्यूनमेव, अतः किञ्चिदेव अहं पश्यामः। सूत्रं चुनाष्टुः अस्ति, धनुष्टङ्कारः, तत्र सकारस्य स्थाने षकारः आगच्छति, तत्र अतः सकारः गच्छति, अनन्तरं तत्र स्थाने षकारः आगच्छति, धनुष्टङ्कारः। तत्र बृहत् टीका, टकारः प्रथमवर्गः, टकारस्य प्रथमवर्गः अपि टा अस्ति, तत् बृहत् टीका, बृहत् टीका। आगृष्टः, तत्र विपरीतरूपेण आगच्छति, षकारः प्रथमम् आगच्छति, तकारः अनन्तरम् आगच्छति, तत् तकारस्य स्थाने टकारस्य प्रथमवर्गः टकारः, तो आगृष्टः इति परिवर्तनं भवति। इष् योग तः, तत्रापि षकारः प्रथमम् आगच्छति, तकारः अनन्तरम् आगच्छति, इष्टः। उत्टङ्गनं, तत्रापि तकारस्य स्थाने टकारः अस्ति, उत्टङ्गनम्, उत्टङ्गनम् इति भविष्यति। अनन्तरम् उद्डयनं, डकारस्य स्थाने डकारः अस्ति, उड्डयनम् इति परिवर्तनं भवति। तत्रापि समानमेव, यः वर्णः अस्ति तत्र तत्स्थाने क्रमेण टवर्गस्य वर्णस्य परिवर्तनं भवति। अवगतं वा? आं महोदय, एक सन्देहम् अस्ति। भवान् शुत्वसन्धि एक अपवादम् उक्तवान्, शा प्लस् ता नो सन्धि, अदे मादिरि डस् इट् अपवादं भवति वा एतत् सन्धि अपि? अपवादं तत्रापि अपवादम् अस्ति। अपवादं तवर्गस्य षकारे शुक्तो न भवति। यदा भवान् षष्ठः एवं भवति, तत् नकारस्य नकारादेशो न भवति। अदि उक्तमस्ति। अहं न पाठयामि किं ब्रह्मः जायते इति। इदानीं सामान्यनियमः अस्ति, टवर्गस्य स्थाने टवर्गः आगच्छति, परन्तु अपवादः अस्ति, तवर्गस्य षकारे शुक्तो न भवति। भवान् षष्ठः एव, नकारस्य अपवादः अपि अपवादः मिलित्वा। भवितव्यं, नकारस्य स्थाने नकारं आगन्तव्यं, परन्तु तत्र नकारः एव तिष्ठति, तत्र सन्धिकार्यं न भविष्यति, भविष्यति इति अपवादः। षट्सन्धः इति अस्ति अपि। महोदय, एक प्रश्नम्, इस् इट् इंटरचेंजेबल? प्रथम आगच्छति, प्रथमवर्गे प्रथमपदे अन्तिमशब्दः, न प्रथमवर्गे द्वितीयवर्गस्य प्रथम, सेम् नियम? अन्तिमवर्णः कः? अन्तिमवर्णः तवर्गः आगच्छति या टवर्गः आगच्छति चेत्
सन्धिकार्यं भवति। अतः षष्ठः भवान्, भवान् इति तवर्गः नास्ति, अतः सन्धिकार्यं न भविष्यति, सुष्ठुसन्धिः न भविष्यति। आम् विपरीतरूपेण विपरीतं करणीयं चेत् षष्ठः प्रथमः आगच्छति, अनन्तरं भवान् आगच्छति, ष्टकारस्य अनन्तरं बकारः आगच्छति, वर्णः आगच्छति, तत्र सुष्ठुसन्धिः न भविष्यति। सुष्ठुसन्धिः टकारस्य तवर्गयोः तदा तवर्गयोः मध्ये तवर्गः परन्तु प्रथमपदस्य अन्तिमवर्णः षकारः अस्ति चेत् परपदस्य आदौ तवर्ग अस्ति चेत् सन्धिः अभवत् खलु सन्धिः भविष्यति। ओन्ली इन् दिस् आर्डर् तवर्ग फॉलोड by shakara there is no sandhi अपवादः भवति। अस्तु। but the other one is prashnaha sh varga पहले the first one is prash तत्तु श्चुत्व सन्धि सन्देह in this sandhi it is a different rule अपवादः is a different शकारः आगच्छति शुष्ठसन्धि, शकारः आगच्छति शुष्ठसन्धि, so shakara is belongs to this group and shakara belongs to shushta sandhi, so that be careful. But other side is remain the same, tagaraha and shakaraha. One side remain the same, that is tavargaha and shakaraha. Next the other side changes into chavargaha shakaraha, no chet tavargaha shakaraha. अस्तु। सो अभवादः अनेकाः सन्ति, परन्तु साधारणनियमः एव पश्यामः। अस्तु महोदय। षट् सन्धः एव भविष्यति, अत्र सकारस्य स्थाने षकारः न आगच्छति इति, सकारस्य षकारदोषः न भवति। षट् सन्धः षट् तरुणाः अत्र तकारस्य स्तकारदेशः न भवति इति किञ्चित् अपवादः अस्ति। अपवादः स्मरणं करणीयं चेत् किञ्चित् क्लेशः भवति। इदानीं वयं सामान्यनियमे एव पश्यामः। अपवादः अन्तिमस्तरे पश्यामः किम् अपवादः अस्ति, कुत्र अपवादः अस्ति। शुष्ठसन्धि और तुष्टसन्धि समानमेव। तवर्गस्य स्थाने क्रमेण शकारः चवर्गः आगच्छति। तुष्टसन्ध्यां तवर्गस्य स्थाने तवर्गस्य सकारस्य स्थाने तवर्गः शकारः आगच्छति इति सामान्यनियमः। तदेव इदानीम् अवगच्छन्तु। अपवादः अग्रे पश्यामः। अपवादः किमपि तादृशं अनेकाः सन्ति, अनेकाः नास्ति, अतः तादृश तत्र वयं ध्यानं न दास्यामः। भवत्याः समीपे सन्धि इति पुस्तकमस्ति खलु। अस्माकं शिक्षापुस्तके अपवादः न दत्तमस्ति, अतः अहं न उक्तवान्, केवलं साधारणनियमः एव उक्तवान्। इदानीं वयं सन्धिकार्यं समापनं कुर्मः, अग्रे गच्छामः।
पुटसङ्ख्या शिक्षापुस्तके अस्ति व्यञ्जनसंख्या अस्ति 18 पुटसंख्या and 19 yeah and 20 आम् तत्र गृहकार्यं दत्तमस्ति गृहकार्यं भवत्यः गृहकार्यरूपेण कुर्वन्तु तत्र पुटसंख्या 21 तत्र 22 तत्र गृहकार्यम् अस्ति तत् गृहकार्यरूपेण कुर्वन्तु अस्तु अद्य नूतन अन्यप्रत्ययः स्क्रीन् दृश्यते वा स्क्रीन् दृश्यते आं महोदय तत्र शारज् प्रत्ययः अन्यः विषयः अस्ति किं नाम प्रत्ययः तत्र सङ्गणदोषमस्ति धातोः परतः योज्यते दोदोः नै धातोः परतः योज्यते उदाहरणं पठ् पठितव्यं पठित्वा तत्र प्रत्ययः इत्युक्ते किम् इति उक्तवन्तः धातोः अनन्तरं यः अक्षराणि पदानि सन्ति ते एव प्रत्ययाः पठ् धातु योग तव्यं पठ्यागत्वा पठित्वा इति प्रत्ययः भविष्यति धातोः अनन्तरं तिङन्तप्रत्ययः अस्ति चेत् पठति इति रूपं भविष्यति कृत् प्रत्ययः अस्ति प्रत्ययात् अनन्तरं प्रातिपदिकं प्राप्नुमः अनन्तरं सुबन्तप्रत्ययः योजयते चेत् नामपदं प्राप्नुमः इति साधारणनियमः धातुः इति प्रकृतिः अस्ति प्रकृतिरूपं तिङन्तप्रत्ययः योजयति चेत् क्रियारूपं निष्पद्यते कृत् प्रत्ययः योज्यते चेत् प्रातिपदिकं प्राप्स्यते प्रातिपदिकात् सुबन्तप्रत्ययः योजयिष्यते चेत् नामपदं प्राप्नुमः इति महोदय कृत् प्रत्ययाः एव कृदन्ताः वा कृतप्रत्ययः कृदन्ताः आम् सत्यं तिङ् प्रत्ययः अकृत् प्रत्ययः द्विविधा अस्ति कृत् प्रत्ययात् अनन्तरं वयं धातु क्रियापदं प्राप्नुमः कृत् प्रत्ययादेव प्रातिपदिकं प्राप्नुमः महोदय प्रातिपदिकम् इत्युक्ते प्रातिपदिकं मूलरूपम् of नामपदं मूलपदम् of नामपदम् अस्तु मूलरूपं how is that related to dhatu because let us say ram रा इति धातुः अस्ति खलु रा इति धातुः अनन्तरं तत्र प्रत्ययः योज्यते चेत् राम इति प्रातिपदिकं प्राप्नुमः रमते इति रामः रा इति क्रियापदमस्ति धातुः अस्ति तस्य कृत् प्रत्ययस्य योजनेन राम इति प्रातिपदिकं प्राप्नुवन्ति अनन्तरं सुबन्तं योजयित्वा रामः इति रूपं नामपदं भविष्यति so just to reiterate that means everything is dhatu in the beginning everything is from dhatu is the moola roopam wow this is something new oh suppose we say pad plus tavadu paditavan is namapadam actually it is not a kriyapadam
पठितवान् इस् विशेषणरूपेण पठितवान् इस् क्रियापदस्य अपि कार्यं करोति परन्तु पठितवान् इति नामपदमेव तत् विशेषणरूपेण प्रयुज्यते प्रत्ययो परस्मैपदी धातूनां कृते शत्रुप्रत्ययः अस्ति अल्पनेपदी धातूनां कृते शानच् प्रत्ययः उभयपदी धातूनां कृते शत्रुप्रत्ययः तथा शानच् प्रत्ययः एव द्वयमपि प्रवर्तते परस्मैपदी धातूनां कृते शत्रुप्रत्ययः आत्मनेपदी धातूनां कृते शानच् प्रत्ययः यदि उभयपदी अस्ति चेत् शत्रुप्रत्ययः शानच् प्रत्ययः द्वयमपि वर्तते शत्रुप्रत्ययः अत् इति अवशिष्यते तत् सकारस्य लोपः भवति ऋकारस्य लोपः भवति केवलम् अत् इति अवशिष्यते पठत् लिखत् वदत् इति प्रातिपदिकम् महोदय शत्रुप्रत्ययः अपि कृत् प्रत्ययस्य अन्ते आगच्छति वा आम् आम् अस्तु But Mahodaya, patat that is not dhatu. Pat is the dhatu. Lik is the dhatu. But here you are telling Pradipadikam only, no? This is Pradipadikam. It is not a dhatu. From Satupratya Pad dhatu, we are adding Satupratya. We get a Pradipadikam as Padat. Dhatu is Pad. Pad yoga Satra. You get Padat. Okay. Dhatu is Pad yoga adana subandha pratyaya अस्ति पडन् इति नामपदम् अन्तिमरूपं भविष्यति अस्तु तो शत्रुप्रत्ययः कर्तृ अर्थकः भवति इस कर्तव्ये भवति पडन् बालकः पडन् अस्ति so तत्र कर्तृर्थः अस्ति महोदय एकनिमिषं जयन्ती भगिनी can you mute yourself, some voice I'm hearing. Thank you. अत्र वर्तमानकालत्वं सूचयति वर्तमानकालत्वं साधारणतया वर्तमानकालत्वं सूचयति परन्तु अहं वदामि चेत् माता पचन्ति गायन्ति अपचत् इति प्रयोगं कुर्मः चेत् साधु वा एकनिमिषं महोदय प्रथमसूची अहं न अवगच्छामि कर्तृ अर्थकः इत्युक्ते किम् कर्तृर्थकः इत्युक्ते कर्तृपदशब्देन एव तत्र प्रयोगः भविष्यति कर्तृपदस्य विशेषणं भवति वा इति अर्थम् अस्तु प्रथमाविभक्त्यां पठन् बालकः गच्छति like that वा No, vibhakti will change according to the vibhakti of the kartapadam, but it is used along with the kartataka rupena eva karmataka nasti iti tatra avgandavyam kartataka eva in both in whatever be the prayoga it will be a kartrus visheshanam kartru visheshanam correct yeah like tavatu like tavatu kartru visheshanam eva वर्तकानात् सूचयेदा अहं वदामि माता गायन्ति अपचत् इति वाक्ये साधुत्वम् अस्ति वा आम् आम् गायन्ति इति दीर्घ गायन्ति इति शत्रुप्रत्ययः स्त्रीलिङ्ग शत्रुप्रत्ययः अस्ति सा गायन्ति ओके पिता गायन् अपचत् इति अहं वदामि पिता गायन् अपचत् इति प्रयोगे साधुत्वम् अस्ति वा इदमस्ति वर्तमानकालत्वं सूचयति परन्तु पिता गायन् अपचत् इति भूतकालं तत्र साधुत्वम् अस्ति वा इत्युक्ते आङ्ग्लभाषायां कण्टिन्यूस् पास्ट् टेन्स् इति साधु वा महोदय इत्युक्ते द फादर् हू वास् सिङ्गिङ्ग् वास् कुकिङ्ग् something like that. See, that father was singing while he cooked. See, that we can interpret it. The father was cooking while he cooked.
See, that is a साधुरूपमस्ति अत्र एकः व्याकरणनियमः यदा तिङन्तवाच्य क्रिया अस्ति तस्य कालमेव तस्यैव प्राधान्यं भवति प्राधान्यक्रिया अस्ति प्राधान्यक्रिया इति पापचत् इति प्रधानक्रिया तस्य कालः कः अस्ति तत्कालमेव तस्य कालः एव गौणक्रियायां भवति प्रत्यान्त वाच्य क्रिया इस लिखन पठन गायन इति प्रत्ययवाच्य क्रियापदमस्ति कृत् प्रत्ययेन पचन इति रूपं भविष्यति परन्तु अपचत् इति तिङ् प्रत्ययस्य रूप योजनेन भविष्यति अतः तिङ् प्रत्ययस्य प्राधान्यं भविष्यति तिङ् प्रत्ययस्य यः कालः अस्ति सः कालः एव कृत् प्रत्ययानाम् अपि भविष्यति अतः पिता पचन् पिता गायन् अपचत् इति साधुरूपमस्ति तस्य अपचत् इति तिङ् प्रत्यय तिङ् वाच्य क्रियापदमस्ति तस्य एव कालः अपि पठन् गायन् इति शत्रुप्रत्ययस्य अपि कालः सूचयति अनन्तरं विशेषणविशेषभावेन प्रयोगः. So then what is the answer for that? That's correct. You were correct. That is what I'm telling you. Whatever is the Kriya Padasya, what is the Kalaha? So the singing father was cooking, something like that. The singing father cooked, something like that. He cooked while singing. इत्युक्ते तिङन्तपदं भूतकाले लङ्लकारे अस्ति खलु महोदय अतः वर्तमानकालत्वं सूचयति that is सामान्य नियमः परन्तु अपवादस्य रूपेण तस्यापि प्रयोगः भविष्यति इति अहम् उक्तवान् साधारणतया वर्तमानकालत्वं सूचयति परन्तु यदा तिङ् प्रत्ययः अस्ति लङ्लकारः अस्ति चेत् तत्र परिवर्तनं भविष्यति इत्युक्ते भविष्यत्काले अपि वक्तुं शक्यते खलु गायन् जनकः गमिष्यति अस्तु स गायन् गमिष्यति इति उक्तवान् so it will I'll be going while singing I will go while singing I'll go with while singing so that also is correct prayoga sadhu prayogah see gadavan asti gadavan asid dvayamapi sadhu tatrapi गतवान् यदि भूतकाल अस्ति चेदपि गतवान् अस्ति गतवान् आसीत् द्वयमपि साधु अस्ति इति वर्तमानकालः आसीत् इति भूतकालः परन्तु द्वयमपि साधु तादृशमेव तत्रापि पचन् अस्ति पचन् आसीत् अपि प्रयोगः भविष्यति साधारणतया वर्तमानकालत्वं सूचयति इति तत्र दत्तमस्ति विशेषणविशेषभावेन प्रयोगः तो विशेषणरूपेण एव विशेषणरूपमस्ति सत्यप्रत्ययः कत्र पदस्य विशेषणं भविष्यति अतः त्रिषु लिङ्गेषु अपि भविष्यति सप्तविभक्तिषु अपि भविष्यति त्रिषु वचनेषु अपि भविष्यति सत्यप्रत्ययः कथं सिद्ध्यते प्रातिपदिका सिद्धिः लट् लकारस्य प्रथमपुरुष बहुवचनान्त स्मरणीय यदि वयं सत्यप्रत्ययस्य प्रातिपदिकं कर्तव्यं चेत् लट् लकार प्रथमपुरुष क्रियापदस्य लट् लकार प्रथमपुरुष बहुवचनान्त रूपं स्मरणीयः यदा लिगन्ति इति बहुवचनरूपमस्ति तत्र ति इति निष्कासितव्यं तत्र किम् अवशिष्यते लिगन् सारी लिखत् हिन्दी इति निष्कासनीयं स लिखत् इति प्रातिपदिकं भविष्यति लिखत् सा पठन्ति पठत् वद् वदन्ति वदत् दिस् इस् द प्रातिपदिकम् ऑफ सत्यप्रत्ययः
लट्लकार प्रथमपुरुषभोजनं स्मृत्वा प्रातिपदिकं वदति खादन्ति खादत् पिबन्ति पिबत् पतन्ति पतत् गच्छति गच्छत् कुप्यन्ति कुप्यत् ताडयन्ति ताडयत् लोलयन्ति तोलयत् गणयन्ति गणयत् चोरयन्ति चोरयत् विशेषण क्रियापदानां प्रातिपदिक सिद्धिः अस्ति लट्लकारे प्रथमपुरुष बहुवचनान्तं स्मृत्वा प्रातिपदिकं वदता कुर्वन्ति कुर्वत् शृण्वन्ति शृण्वत् क्रीडन्ति क्रीणत् रुदन्ति रुदत् शक्नुवन्ति शक्नुवत् जानन्ति जानत् प्राप्नुवन्ति प्राप्नुवत् गृह्णाति गृह्णन्ति गृह्णत् बध्नान्ति बध्नन्ति बध्नत् बिभ्यति बिभयत् बिभ्यत् should be I think it is Tangana dosha asti dada dadadi dadat juhpadi juhpat पुल्लिंग प्रथमा विभक्ति रूपम अदे कदम पुल्लिंग प्रथमा विभक्ति रूपम लट्लकारस्य प्रथमपुरुष बहुवचनान्त स्मरणीय लिख लिखन्ति तत्र ति इति निष्कासितव्यम् अवशिष्यते लिखन् तत्र लिख इति धातोः लिखन्ति इति बहुवचन रूपं तत्र ति इति प्रत्ययः अपसरति चेत् लिखन् इति प्रथमपुरुष एकवचनं भविष्यति लिखन् सिमिलर्ली पठन् पठन्ति पठन् वद वदन्ति वदन् पुल्लिंग प्रथमाविभक्ति रूपम् अस्ति गादन्ति गादन् पिबन्ति पिबन् पतन्ति पतन् गच्छन्ति गच्छन् कुप्यन्ति कुप्यन् ताडयन्ति ताडयन् तोलयन्ति तोलयन् गणयन्ति गणयन् चोरयन्ति चोरयन् तो प्रथमपुरुष बहुवचनान्त रूपात् वयं पुल्लिंग प्रथमाविभक्ति सप्तप्रत्ययरूपं प्राप्नुमः खादन् पिबन् पदन् गच्छन् कुप्यन् ताडयन् तोलयन् गणयन् चोरयन् तत्र रूपमस्ति नन् दो दः पठन् पठन्तौ पठन्तः इति रूपं भविष्यति प्रथमाविभक्तौ पठन् पठन्तौ पठन्तः So, Mahodaya, ekanimisam. Lik is the dhatu, that is the original form. Likat becomes the pratipadigam, and then Shabda Rupam is likan, likantau, likantaha. Is that right? लिखन् लिखन् yeah, correct लिखन् लिखन्तौ लिखन्तः Oh, धन्यवाद. प्रातिपदिक means लिखत् but the प्रथम पुरुष एकवचन रूपम will be पुल्लिंग प्रथमा विभक्ति रूपम अस्ति पठन् पठत् इति प्रातिपदिकं पुल्लिंग रूपमस्ति पठन् स्पष्टं वा पठत् इति प्रातिपदिकं पठन्ति इति बहुवचनं तत्र ति इति निष्कासितव्यं अपसरणं सरणीयं चेत् पठन् इति शेषः अस्ति शेषभागः अस्ति सो पठन् इति पुल्लिंग प्रथमाविभक्तिरूपम् अस्ति तत्र पठन् पठन्तौ पठन्तः इति रूपं भविष्यति रूपाणि भविष्यन्ति पठन् बालकः पठन्तौ बालकौ पठन्तः बालाः This is also similar to Gadavan, Gadavanto, Gadavandaha. तादृशमेव लट्लकार प्रथमपुरुष बहुवचनान्त स्मरणीय विशेष क्रियापदानां कुर्वन्ति कुर्वन् क्रीणन्ति क्रीणन् शक्नुवन्ति शक्नुवन् प्राप्नुवन्ति प्राप्नुवन् बध्नन्ति बध्नन् शृण्वन्ति शृण्वन् रुदन्ति रुदन् जानन्ति जानन् गृह्णन्ति गृह्णन् तत्रापि नौ दौ दः दट् इस् कुर्वन् कुर्वन्तौ कुर्वन्तः शृण्वन् शृण्वन्तौ शृण्वन्तः इति रूपं भविष्यति प्रथमपुरुष एकवचने सप्तप्रत्यय विशेष क्रियापदानां पुल्लिंग प्रथमाविभक्तिरूपं तत्र पश्यतु ददति इति बहुवचनरूपम् अस्ति बिभ्यति इति बहुवचनरूपम् अस्ति ददति इति बहुवचनरूपं
ददाति ददतः ददति इति रूपमस्ति। तो ददति इति बहुवचनरूपं बहुवचनवचनमस्ति। तत् ददत् तत्र ददत् इति प्रथमाविभक्तिपुल्लिङ्गरूपं भविष्यति। ददत् बिभ्यत् ददत् ददत् तथा तु तहो तः ददत् ददतौ दतः दतः दततः दततः इति रूपं भविष्यति विशेषक्रियापदानां। ददत् बिभ्यति मरुत् मरुत् शब्दः इव महोदय। मरुत् शब्दः इव मरुत् शब्दः इव करेक्ट्। शत्रन्तं वाक्यं वददा वृद्धः गच्छति वृद्धः गच्छन् अस्ति समान अर्थः एव। वृद्धः गच्छति तत्र समान अर्थः वृद्धः गच्छन् अस्ति। तत्र कंटिन्यूअस प्रेजेंट टेंस नास्ति। वृद्धः गच्छन्, can we stop there? गच्छन् अस्ति गच्छन् वृद्धः इति we can say. वृद्धः गच्छन्. Can I stop there? No, gachan vruddha you can say, because that is a visheshana. So visheshana should be before the visheshyam. Gachan vruddha asti. Astu. Gachan vruddha pashyadu. Sorry, gachandam vruddham pashyadu you can use it, but vruddha gachan idi सम्यक् नास्ति। सम्यक् अस्तु, धन्यवादः। बालः क्रीडति बालः क्रीडन् अस्ति। कथं प्रयोगं करणीयः इति उक्तवन्तः। बालः क्रीडति इति तस्य अर्थः समानार्थकः बालः क्रीडन् अस्ति। भक्तः नमति भक्तः नमन् अस्ति। युवकः पश्यति युवकः पश्यन् अस्ति। नर्तकः नृत्यति नर्तकः नृत्यन् अस्ति। रमेशः लिखति रमेशः लिखन् अस्ति। विभक्तिरूपं पश्यतु। पठन् पठन्तो पठन्तः पठन्तं पठन्तो पठतः पठता पठद्भ्यां पठद्भिः पठते पठद्भ्यां पठद्भ्यः पठतः पठद्भ्यां पठद्भ्यः पठतः पठतोः पठतां पठति पठतोः पठत्सु। ये पठन् ये पठन्तो ये पठन्तः। अवगतं वा? भवान् भवन्तो भवन्तः इति रूपमेव सामान्यरूपमेव। भवन्तं भवन्तो भवतः भवतः भवद्भ्यां भवद्भिः पठते पठद्भ्यां पठद्भ्यः पठतः पठद्भ्यां पठद्भ्यः पठतः पठतोः पठतां पठति पठतोः पठत्सु। इति स्त्रीलिङ्गं अग्रे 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 आगच्छति। विशेषक्रियापदस्य रूपमस्ति। ददत् ददतौ ददतः ये ददतं ददतौ ददतः दददा ददद्भ्यां ददद्भिः ददते ददद्भ्यां ददद्भ्यः ददतः ददद्भ्यां ददद्भ्यः ददतः ददतोः ददतां ददति ददतोः ददत्सु। मरुत् मरुत् शब्दवत् मरुत् मरुदो मरुदः ददत् बिभ्यत् जाग्रत् दरिद्रत् ये सब समान एव। तत्र शत्रन्तस्य विशेषणत्वेन प्रयोगः। बालकः पठन् लिखन्ति पठन्तं बालकम् आह्वयतु। तत्र पठन्तम् इति द्वितीया विभक्तौ अस्ति। पठन्तं बालकम् आह्वयतु। पठता बालकेन सम्यक् खादितव्यं। पठता इति तृतीया विभक्ति। पठता बालकेन सम्यक् खादितव्यं। पठते बालकाय चायपानं ददातु। पठते चतुर्थी विभक्ति। पठते बालकाय चायपानं ददातु। पठतः बालकात् टिप्पणीं स्वीकरोतु। पंचमी षष्ठी समानमेव। पठतः बालकस्य नाम अरविन्दः। पठति बालके मम विश्वासः अस्ति। ये पठन् बालकः अत्र आगच्छतु इति शत्रन्तविशेषणत्वेन प्रयोगः अस्ति। भवतः पुस्तके किमस्ति एकनिमिषम्। महोदय एकः प्रश्नः। पठता बालकेन
श्लोकः उद्यते इति कर्मणि प्रयोगे अपि वक्तुं शक्यते वा? आम् आम् अस्तु। तथा कर्मणि अपि शानच् प्रत्ययस्य कर्मणि प्रयोगः अपि अस्ति। अग्रे पश्यामः। तत्र तु कर्ता तृतीया विभक्त्या अस्ति, तर्हि शत्रुप्रत्ययस्य अपि तृतीया विभक्ति स्वीकरणीया वा? तत्र शत्रुप्रत्ययस्य आत्मनेपदित्वं न भविष्यति खलु, अतः परस्मैपदित्वं न भवति, अतः आत्मनेपदित्वरूपेण एव करणीयं। शानच् प्रत्ययस्य एव शानच् प्रत्ययः शत्रुप्रत्ययस्य न भविष्यति। शानच् प्रत्ययस्य एव कर्मणि रूपे, शानच् प्रत्ययस्य रूपेण वयं शत्रुप्रत्ययः अपि प्रयोगं कर्तुं शक्नुमः। पड्यमानः इति अहं कर्तुं शक्नुमः। पड् इति परस्मैपदी अस्ति, परन्तु पड्यते इति आत्मनेपदी रूपं भविष्यति। तत्र कर्मणि प्रयोगः, तत्र शानच् प्रयोगः पड्यमानः इति वयं प्रयोगं कर्तुं शक्नुमः। अग्रे पठामः कथं करणीयम् इति। रामः धावत् मृगम् अनुसृतवान्। तत्र धावत् इति प्रातिपदिकम्, तत्र मृगम् अनुसृतवान्, तत्र किमस्ति? धावन्तं मृगम् अनुसृतवान्, तत्र द्वितीया विभक्ति भविष्यति। रामः धावन्तं मृगम् अनुसृतवान्। पिबत् बालकस्य नाम किम्? तत्र बालकस्य इति विशेष्यमस्ति, तत्र षष्ठीविभक्तौ अस्ति, ततः पिबत् अपि षष्ठीविभक्त्या पिबतः। दुग्धं पिबतः बालकस्य नाम किम्? मित्रेण इति तृतीया विभक्ति, तथा गच्छत् इति शत्रुप्रत्ययस्यापि तृतीया विभक्ति। गच्छतः मित्रेण विषयः सूचितः। बालकाः क्रीडन्तः, क्रीडन्त कोलाहलं कुर्वन्ति, तत्र बालकाः इति कर्तृपदमस्ति। क्रीडन्तः कोलाहलं कुर्वन्ति, क्रीडन्तः बालकाः कोलाहलं कुर्वन्ति, बालकाः क्रीडन्तः कोलाहलं कुर्वन्ति। वयं साधु। सम्यक् नृत्यत् नर्तकाय पारितोषिकं देहि। तद्य चतुर्थी, तो नृत्यत् इति चतुर्थे नृत्यते बालक नर्तकाय पारितोषिकं देहि। गच्छत् सिंहात् सर्वे भीताः। गच्छतः तो आगच्छतः, आगच्छतः सिंहात् सर्वे भीताः। एक प्रश्न महोदय, so this word goes with the kartru. कर्तृपदेन सह गच्छति। So it should be how does that become? Ramah dhavantam mrigam. मृगम is the कर्तृपदम, no? Rama is not. Who is running? कहाँ धावति? Oh, मृगम एव धावति खलु। okay. So धावन्तं मृगम. So we shouldn't take the kartrupadam of the actual sentence. It should be unit. That dhavantam mrigam is the unit. That unit only you have to take. So like how we did in Tavatu, we can split correct. this into two sentences, and Yes. look, the second sentence it will be a karta. So first sentence should have been Rama Davan mrigam asti, Ramah mrigam anushrutavan. So then you join the two sentences. Dhavantam mrigam Ramah anushrutavan. Iti bhi sadhu khali. Dhavantam mrigam Ramah anushrutavan. तथापि प्रथम वाक्य प्रथम पदम् अस्ति मृगं, धावन्तं मृगम्। I think there's the confusion is mrigam is mrigam is the mrigam is being qualified by the word dhavat. So that is why the usage. So which is qualifying which? Asya visheshanam asti iti tadashtavyam. So dhavantam is the visheshanam to mrigam, not Ramaha. So that is why dhavantam mrigam pashyatu. Suppose dhavantam mrigam pashyatu, if I say, then there will be a confusion because Ramaha is there in the beginning. That is why confusion. Can we say Ramaha dhavan
Mrugam anusrutavan. That is No, everything become Pradama Vibhakti. That means it is not Dvitiya Vibhakti. Yeah, Prathama. अत्र तु रामः अनुसृतवान् कम् अनुसृतवान् तर्हि मृगम् अनुसृतवान् कीदृशः मृगः तावन्तं मृगम् तत्र कर्मपदमस्ति मृगम् शब्दप्रयोग अत्र मृगस्य कृते कृतमस्ति अतः तावन्तं मृगमस्ति रामस्य कृते नास्ति रामस्य कृते अपि कर्तुं शक्नुमः धावन् रामः धावन्तं मृगम् अनुसृतवान् तथापि कर्तुं शक्नुमः परन्तु अत्र मृगम् इति पदस्य विशेषणं धावन्तं दुग्धं पिबत् बालकस्य नाम किं तत्रापि पिबति इति बालकः एव पिबति दुग्धस्य विशेषणं नास्ति बालकस्य विशेषणमस्ति पिब् धातुः पि धातुः पिबतः बालकस्य नाम किं दुग्धं पिबतः बालकस्य नाम किं So by the same logic, the first sentence also you can still say Ramaha Dhavan if we apply the same logic there. रामः धावन् धावन्तं मृगम् अनुसृतवान्. Now, which is running? See, the thing is, in the Patay, the Vaki, Dhavanam Kriya Kaha Karodi. Dhavana Kriya Kaha Karodi. Sa Ramaha he can also do, right? The animal can be going and he can run behind the animal. So then that's you can, also possible. Then that sentence should be dash Ramaha Mrgam Anusudavan. Okay, So got Dhavan it. Ramaha Mrgam Anusudavan. So the question is from such a way that they want to see the Mrgam. Mrgam should be qualified by Dhavan. So Mrgam is running. Okay. So Rama followed it. That is the thing. That is the meaning. So you can interpret anyway. See, if you interpret that way, Ramaha, running Ramaha followed the Mrgam, then we can say Dhavan Ramaha Mrgam Anusudavan. That also we can say. But here the meaning is given to Mrgam. But you understood the concept. Only thing is that where to use it, how to use it, where to. Yes. The concept should be clear. That's all. So here Balakasya nama kim. So Balakasya is the Visheshan of Balaka says Pibadaha. So Dugdam Pibadaha Balakasya nama kim. So that is the Visheshana. Gachat Mitrena Visheha Sujitaha. So Mitrena is the Visheshyam. So Gachada Mitrena Visheha Sujitaha. Balagaha Kidandaha Kolahalam Kurvandi. Kidandaha Balagaha Kolahalam Kurvandi. Kalaha Kidandaha Kolahalam Kurvandi. Vayamavi Sadhu. Samyak Nartagaya Baldosham Dehi. Nartagaya is the Chaturthi. Samyak Nityade Nartagaya Baldosham Dehi. Sumhat Sarve Vidaha. Agachadaha Sumhat Sarve Vidaha. अवगतं वा प्रश्नः अस्ति इदानीं स्त्रीलिङ्गं पश्यामः सारी स्त्रीलिङ्गं नास्ति नपुंसकलिङ्गम् अस्ति पडत् पडति पडन्ति पडत् पडति पडन्ति पडदा पडद्भ्यां पडद्भिः पडते पडद्भ्यां पडद्भ्यः पडदः पडद्भ्यां पडद्भ्यः पडदः पडदोः पडतां पडति पडदोः पडसु ये नपुंसकलिङ्गः अस्ति प्रथमपङ्क्ति या द्वितीयपङ्क्ति एव भिन्नः अन्य सर्वे पुल्लिङ्गवदेव पडदा पडद्भ्यां पडद्भिः पडते पडद्भ्यां पडद्भ्यः पडदः पडद्भ्यां पडद्भ्यः सर्वे समानः अस्ति प्रथमपङ्क्तिद्वयं पडत् पडति पडन्ति पडत् पडति पडन्ति अत्र पडन्ति इति क्रियापदमस्ति तद् भिन्नः अतः पडन्ति इति सत्र प्रयोगः अस्ति
तत्र गच्छतु गच्छत् यानं शब्दं करोति तत्र यानम् इति नपुंसकलिङ्गे अस्ति अतः गच्छत् इति प्रथमा विभक्ति गच्छत् यानं शब्दं करोति अत्र पश्यतु गच्छन्ति यानानि शब्दं कुर्वन्ति तत्र गच्छन्ति इति शत्रुप्रत्ययः अस्ति गच्छन्ति यानानि शब्दं कुर्वन्ति तत्र भिन्नः अर्थः गच्छन्ति यानानि शब्दं कुर्वन्ति गच्छन्ति इति क्रियापदमस्ति अपि अस्ति इति शत्रुप्रत्ययः अपि गच्छन्ति एव कार्यं कथं चलत् अस्ति कार्याणि कथं चलन्ति सन्ति तत्र समान भिन्नता अस्ति तत्र रिक्तस्थानं पूरयतु अपनेत्रम् अधः दाश् अस्ति उपनेत्रम् इति नपुंसकलिङ्गे अधः पतत् उपनेत्रम् अधः पतत् अस्ति पुष्पाणि एव नपुंसकलिङ्गं विकसत् सो विकसन्ति पुष्पाणि पश्यामि यानात् जनाः अवतरन्ति तिष्ठतः तत् समानेव तिष्ठतः यानात् जनाः अवतरन्ति जले पुष्पं पतितं प्रवहति जले पुष्पं पतितं प्रवहति इति सप्तमी विभक्तिः अस्ति जले जले प्रवहति जले पुष्पं पतितं मित्राय जलं ददातु आगच्छते मित्राय जलं ददातु तत्र नपुंसकलिङ्गस्य रूपाणि तानि शत्रुप्रत्ययः स्त्रीलिङ्गप्रथमाविभक्तिरूपम् लट् लकार प्रथम पुरुष एकवचनान्तं परिशीलयामः पठति लिखति वदति गच्छति खादति पिबति गायति तत्र ति इति नमति ति इति पूर्वः ह्रस्व अकारः अस्ति ति पूर्वात् ह्रस्व अकारः अस्ति पठ प्लस् ति पठति ति पूर्वात् ति इति प्रत्ययस्य पूर्वात् ह्रस्व अकारः अस्ति ह्रस्व हकारः अस्ति चेत् अत्र अन्यः अस्ति अत्र लट् लकारस्य प्रथमपुरुषेकवचनान्तं परिशीलयामः करोति जानाति शृणोति गृह्णाति शक्नोति ददाति रोदिति चिनोति अत्र ति इति प्रत्ययात् पूर्वं ह्रस्व अकारः विना अन्य कोऽपि स्वरः अस्ति करोति तत्र ओकारः अस्ति जानाति यत्र आकारः अस्ति शृणोति यत्र ओकारः अस्ति गृह्णाति आकारः अस्ति शक्नोति ओकारः अस्ति बध्नाति आकारः अस्ति ददाति इति आकारः अस्ति रोदिति इति इकारः अस्ति चिनोति इति ओकारः अस्ति ह्रस्व अकारः नास्ति स्त्रीलिङ्ग प्रथमाविभक्तिरूपं ति पूर्वह्रस्वरूप आकारः अस्ति चेत् पठति पठन्ति इति स्त्रीलिङ्गरूपं यदा क्रियापदौ ह्रस्व ति इति प्रत्ययात् पूर्वं ह्रस्व अकारः अस्ति चेत् तस्य रूपं भवति पठति इति पठन्ति लिखति लिखन्ति वदति वदन्ति इति रूपं भविष्यति खादति खादन्ति पिबति पिबन्ति नमति नमन्ति ह्रस्व अकारः अस्ति चेत् दर्शनीयम् द्रष्टव्यम् अनन्तरं तस्य शत्रुप्रत्ययः करणीयः पठति पठन्ति लिखति लिखन्ति वदति वदन्ति गच्छति गच्छन्ति खादति खादन्ति पिबति पिबति नकारः दृश्यते परन्तु ति पूर्वह्रस्वकार विना अन्य कोऽपि स्वरः अस्ति चेत् बहुवचनरूपं दृष्ट्वा परिवर्तनं करोतु करोति कुर्वन्ति तत्र कुर्वति इति भविष्यति कुर्वति तत्र ईकारः भवति कुर्वति कुर्वत्यो कुर्वत्यः करोति कुर्वन्ति कुर्वति बध्नाति बध्नन्ति बध्नति जानाति जानति जानति ददाति ददति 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 दीर्घविकारं भविष्यति शृणोति शृण्वन्ति शृण्वति रोदिति रोदन्ति रुदति गृह्णाति गृह्णति चिनोति चिन्वति शक्नोति शक्नुवति क्रीणाति क्रीणति सत्रप्रत्ययः सत्रान्तं वाक्यं वृद्धा गच्छति वृद्धा गच्छन्ति अस्ति बालिका क्रीडति बालिका क्रीडन्ती अस्ति
भक्ता नमति, भक्ता नमन्दी अस्ति, युवती पश्यति, युवती पश्यन्ती अस्ति, नर्तकी नृत्यति, नर्तकी नृत्यन्ती अस्ति, गिरिजा लिखति, गिरिजा लिखन्ती अस्ति। तत्र रूपाणि पठन्ति, पठन्त्यो, पठन्त्यः, पठन्तीं, पठन्त्यो, पठन्त्यः, पठन्तीं, पठन्त्यो, पठन्तीः, पठन्त्या, पठन्तीभ्यां, पठन्तीभिः, पठन्त्यै, पठन्तीभ्यां, पठन्तीभ्यः, पठन्त्याः, पठन्तीभ्यां, पठन्तीभ्यः, पठन्त्याः, पठन्त्योः, पठन्तीनां, पठन्त्यां, पठन्त्योः, पठन्तीषु, हे पठन्ति, हे पठन्त्यो, हे पठन्त्यः। इति स्त्रीलिङ्गरूपं। यत्र ह्रस्व अकारः अस्ति प्रथम एकवचन रूपे। सत्रप्रति अभ्यासः। पठत् पुत्रीं दृष्ट्वा माता तुष्टा, पठन्तीं पुत्रीं दृष्ट्वा मातां तुष्टा, रुदत्, रुदती बालिका शालां गच्छति, आगम कुर्वती महिला, कुर्वत्यै महिलायै चायपानं ददातु। यदा सुन्नत्या भगिन्या समयः विस्मृतः, परितः पश्यत्, पश्यन्त्याः परितः पश्यन्त्याः विमलायाः धनस्यूतः नष्टः। श्लोकं वदन्त्यां बालिकायाम् उत्तमस्मरणशक्तिः अस्ति। एकनिमिषं महोदय, what is this? अभ्यासः पठत् इति रूपं पठन्तीं, so okay, द्वितीया विभक्ति स्त्रीलिङ्गे। Okay, पुत्री। Okay, okay. पठन्तीं। आमामाम्, okay. That is नदी, नदी, नदी। नदी शब्दवत्, आमामाम्। तत्र नकारः दृश्यते, यस्य ह्रस्व अकारः अस्ति चेत् नकारः दृश्यते, परन्तु ह्रस्व अकारः नास्ति चेत् नकारः न दृश्यते। रुदत्, रुदति इति रूपं, रुदति, रुदत्यो, रुदत्यः, नकारः न दृश्यते, यत्र नकारः दृश्यते। पठन्तीं, सर्वत्र नकारः अस्ति, नकारः अस्ति। पठन्ति, पठन्त्यो, पठन्त्यः, पठन्तीं, पठन्त्या, पठन्त्यै, पठन्त्याः, पठन्त्याः, पठन्त्यां, पठन्त्या, पठन्ति। यत्र ह्रस्व अकारः अस्ति क्रियापदे, पद पठति, लिखति, तत्र सर्वेषां कृते ह्रस्व अकारः अस्ति, ति इति प्रत्ययस्य पूर्वं। परन्तु यत्र ह्रस्व अकारः भिन्नः अस्ति चेत् तत्र नकारः न दृश्यते। अवगतं वा? आं महोदय। So it will be rodati will रोदिति कारणात् वा? नदी शब्दवदेव, परन्तु नकारः न दृश्यते। रोदति। तो लट्लकार प्रथमपरिच्छेद रूपं रोदिति वा? हाँ, रोदिति। रोदिति, रुदितः, रुदन्ति इति रूपमस्ति। रोदिति, रुदतः, रुदन्ति विशेषणरूपमस्ति। तत्रापि कुर्वती, कुर्वती आल्सो वित् नकारः नास्ति। कुर्वती, कुर्वत्यो, कुर्वत्यः, तो कुर्वत्यै। नकारः अस्ति चेत् कुर्वन्त्यै इति भविष्यति, नकारः नास्ति चेत् कुर्वत्यै एव। शृण्वत्, पश्यत्, पश्यत् इति तत्र नकारः पश्यति, नकारः ह्रस्व अकारः अस्ति, अतः पश्यन्त्याः। वदन् आल्सो इस् सिमिलर्, नकारः श्रूयते, वदन्त्याम्। तत्र भगवद्गीतायां श्लोकः अस्ति, नैव किञ्चित् करोमि इति युक्तो मन्येत तत्त्ववित्, पश्यन्, शृण्वन्, स्पृशन्, जिघ्रन्, नश्नन्, अस्नन्, गच्छन्, श्वसन्। पश्यत्, पश्यत् इति रूपं, पश्यन्, शृण्वत्, शृण्वन्, स्पृशत्, स्पृशन्, जिघ्रत्, जिघ्रन्, अस्नन्, अस्नत्, अस्नन्, गच्छत्, गच्छन्,
Shopat, Sopan. Shosat, Shosan. This is a sloga from Bhagavad Gita 4.8, 5.8. Tatra Satr Pratyaya अस्ति. प्रलपन विसृजन गृह्णन Unmission, निमिषन nimishan, निमिषन नबि इंद्रियाणि इंद्रियार्थेषु धारयन्. प्रलपन विसृजन गृह्णन उन्मिषन निमिषन इंद्रियाणि इंद्रियार्थेषु वर्तन्तः इति धारयन्. हम स्थगयामः. शानच् प्रत्ययः अनन्तरं पश्यामः. महोदय, we are a bit overloaded. अग्रिमसप्ताहे किमपि अभ्यासः ददातु महोदय. अग्रिमसप्ताहे नास्ति यत्र, अतः भवतः अवकाशः भविष्यति. अग्रिमसप्ताहे अहं संस्कृतभारत्याः किञ्चित् प्रोग्राम् कश्चन कार्यक्रमः अस्ति, तत्र अहं गच्छामि. सप्ताहद्वयम् अहं न भवामि. अहं पृच्छामि हरवर्धमहोदयं सः स्वीकरोति वा इति. स्वीकरोति चेत् स करोति. अतः नो चेत् अवकाशः भविष्यति. अनन्तरं पश्यामः. अहमपि too much overload, so ज्ञानं बहु too much idea. अहम् एतत् चिन्तयामि. सर्वे रेकॉर्डिंग स्टॉप करोतु.